भगवते वासुदेवाय। ॐ अज्ञानतिमिरान्धस्य ज्ञानं शलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतोऽक्लेशनाशाय गोविन्दाय नमो नमो। श्रीमद्भगवद्गीता। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे।